श्रीशनिवज्रपञ्चरकवचम्। ब्रह्म उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्चरसंज्ञकम्। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अस्य श्रीशनैश्चर वज्रपञ्चरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः। श्रीशनैश्चरः देवता श्रीशनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः शिरसि कश्यप ऋषये नमः। मुखे अनुष्टुप् छन्दसे नमः। हृदि श्रीशनैश्चर देवतायै नमः। सर्वाङ्गे श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगाय नमः। ध्यानम् नीलाम्बरो नीलवपुक्रीटी गृध्रस्थितस्त्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। कवचं शिरः शनैश्चर पातु फालं मे सूर्यनन्दनः। नेत्रे चायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरुममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यैर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीशनिवज्रपञ्चरकवचं सम्पूर्णम्।